श्रीमते रामानुजाय नमः। श्रीमद्भागवतम् काण्डम् 1 अध्यायम् 1। हरे कृष्ण। जन्मादि अस्य यतोऽन्वयात् इतरतः सार्थेषु अभिज्ञस्वरात् तेने ब्रह्मकृताय आदिकवये मुह्यन्ते यत्सूरयः तेजो वारिमृतां यथा विनिमयो यत्र त्रिसर्गो मृषा ताम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। प्रोज्झितकैतवो अत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवम् अत्र वस्तु शिवतं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सत्यो कृती अवरुध्यते अत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखातमृतद्रवसंयुतं पिबत भागवतं रसम् आलयं मुहुरहो रसिका भुवि भावुकाः। नैमिषे निमिषक्षेत्रे ऋषयः सौनकादयः छत्रं स्वर्गाय लोकाय सहस्रसमम् आसत। त एकदा तु मुनयः प्रातर्हुदहुदाख्यै सत्कृतं सूतम् आसीनं पप्रच्युः इदम् आदरात्। ऋषयोऽचुः द्वया खलु पुराणानि सेदिहासानि शानका आख्यातानि अपि अधीतानि धर्मशास्त्राणि यानि बुध यानि वेदविदां श्रेष्ठो भगवान् बादरायणः अन्ये च मुनयः सूत परावरविदो विदुः वेत्तद्वं सौम्य तत्सर्वं तत्त्वतस्तत् अनुग्रहात् भ्रूयोस्निग्धस्य शिष्यस्य गुरवो गुह्यम् अभीबुध तत्र तत्राजसायुष्मन् भवता यत् विनिश्चितं पुंसाम् एकान्ततः श्रेयस्तन्न संसितुम् अर्हसि। प्रायेणाल्पायुष सभ्यकलाव अस्मिन् युगे जना मन्दा सुमन्दमतयो मन्दभाग्या हि उपद्रुताः भूरि कर्माणि श्रोतव्यानि विभागशः अतः सातोऽत्रयत्सारं समुद्धृत्य मनीषया ब्रूहि भद्राय भूतानां येनात्मा सुप्रसीदति। उत जानासि भद्रं ते भगवान् सात्वतां पतिः देवक्यां वासुदेवस्य जातो यस्य चिकीर्षया तन्न शुश्रूषमाणानाम् अर्हसि अङ्गानुवर्णेतुं यस्यावतारो भूतानां क्षेमाय च भवाय च आपन्न संस्मृतिं घोरां यन्नाम विवचो कृणन् ततः सत्यो विमुच्येत यत्पिबेति स्वयं भयम् यत्पादसंश्रयासूद मुनयः प्रचमायना सत्य पुनन्ति उपस्पृष्टा स्वर्धूनि आपोऽनुसेवया को वा भगवतस्तस्य पुण्यश्लोकेत्यकर्मणः शुद्धिकामो न शृणुयात् यच कलिमलापहं तस्य कर्माणि उदाराणि परिगीतानि सूरिभिः ब्रूहि न श्रद्धदानानां लीलया ततः कला अताख्या हि हरेर्धीमन् अवतारकथा सुपाः
लीला विततस्वैरम् ईश्वरस्यात्ममायया वयं तु न वितृप्याम उत्तमश्लोकविक्रमे यच्छृण्वतां रसज्ञानां स्वादु स्वादु पदे पदे घृतवान् किल कर्माणि सह रामेण केशवः अतिमर्त्यानि भगवान् कूटकपट मानुषः कलिम् आगतम् आज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीना दीर्घचत्रेण कथायां सक्षणाहरे त्वं न सन्दर्शितोऽत्र दुस्तरं निस्तितीर्षतां कलिं सत्त्वहरं पुंसां कर्णधारयिवार्णवम् ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मवर्मणि स्वां काष्ठाम् अतुनोपेत्ते தர்மகம் சரணம் கதக. ஸ்ரீமத் பாகவதம் முதல் காண்டத்தின் அந்த முனிவர்களோட கேள்விகள்ங்கிற தலைப்பு இருக்கக்கூடிய அந்த முதல் அத்தியாயம் நிறைவு பெறுகிறது. கிருஷ்ணார்ப்பணம்.